विद्या भूति विवेक शांति समता सौभाग्य वृद्धि प्रदा दिव्या दिव्य विभासित शुभा दीपावली दीप्यताम्। नमो नमः संस्कृतानुरागिणः अस्माकं प्रियाः श्रोतारः। सर्वादौ भवद्भ्यः भवतीभ्यश्च दीपावल्याः अशेषाभिः शुभकामनाभिः सह संस्कृत साप्ताहिक कार्यक्रमस्य 20तमम् अंकम् आदाय समुपस्थिताहं कार्यक्रम प्रस्तोत्री साधना शर्मा। प्रियाः श्रोतारः, कोविड-19 महामारीं विरुध्य युद्धाय एकीभूय त्रयाणां सरल सुरक्षोपायानां संकल्पं स्वीकुर्वन्तु। मुखावरकं धारयन्तु, 2 गज परिमित दूरतां परिपालयन्तु, नियमित समयस्य अन्तराले हस्तौ प्रक्षालयन्तु। भो मित्राणि, महाभारते शान्तिपर्वणः 49 अध्याये पूजिनी नामिका पक्षिणी राजानं ब्रह्मदत्तं मित्रस्य विषये किं कथयति? अस्माकं सहयोगी कथयन् अस्ति नरेन्द्र सेमवालः। विद्या शौर्यं च दाक्ष्यं च बलं धैर्यं च पंचमम् मित्राणि सहजान्याहुर् वर्तयन्ति हतैर्बुधाः। विद्या, शूरवीरता, दक्षता, बल और धैर्य, ये पांचों ही मनुष्य के स्वाभाविक मित्र हैं। विद्वान पुरुष इनके द्वारा ही जगत के सारे कार्य करते हैं। उत्साह संपन्नमदीर्घ सूत्रं क्रिया विदिक्यं व्यसनेष्वसक्तं शूरं प्रतिज्ञं दृढसौहृदं च लक्ष्मीः स्वयं याति निवास हेतोः। प्रियाः सहृदयाः, अद्य दीपावली पर्वणि प्रायः सर्वत्र लक्ष्मीः पूज्यते। दुर्वासा महर्षेः शापितेन इन्द्रेण कृतं महालक्ष्म्यष्टकं रमणीये स्वरे गायति मम सहयोगिनी लता आर्यवशिष्ठः। आयान्तु मिलित्वा भजावः। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तुते। महालक्ष्मी नमोऽस्तुते। अयि रसिकाः श्रोतारः, उक्तमेव वाणिज्ये वसते लक्ष्मीः तत् अर्धं कृषिकर्मणि तत् अर्धं राजसेवायां भिक्षायां नैव च। इदानीम् अस्मिन् सप्ताहे विश्वस्य समस्ताः वार्ताः प्रस्तौति अस्माकं सहयोगी पुरुषोत्तम शर्मा। शृणुमस्तावत्। प्रधानमन्त्री नरेन्द्र मोदी आसियान भारत शिखर सम्मेलनं समबोधयत्। अत्रावसरे तेनोक्तं यत् भारतस्य एक्ट ईस्ट पॉलिसी इत्यस्य मूलकेन्द्रम् आसियान विद्यते। जवाहरलाल नेहरू विश्वविद्यालयस्य परिसरे स्वामिनः विवेकानन्दस्य प्रतिमायाः अनावरणं सञ्जातम्। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् इयं न केवलं प्रतिमा अपितु भारतीय चिन्तनस्य मुख्या प्रेरकशक्तिरस्ति। जयपुरे जामनगरे च राष्ट्रियायुर्वेद संस्थानद्वयं राष्ट्राय समर्पिते। पञ्चमे राष्ट्रियायुर्वेद दिवसावसरे प्रधानमन्त्रिणा नरेन्द्र मोदिना इमे संस्थाने उद्घाटिते। उत्तराखण्ड संस्कृत अकादम्या राज्यस्थापनावसरे संस्कृत शिक्षण सम्बद्धा राष्ट्रिया अन्तर्जालीया संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां विद्वद्भिः संस्कृतोन्नयनाय निजविचाराः उपस्थापिताः। बिहार विधानसभा निर्वाचनेषु राष्ट्रिय जनतान्त्रिक संयुत्या विजयोऽधिगतः। विजयानन्तरं राजधान्यां पटनायां एनडीए संयुत्या उपवेशनम् आकारितम्।
अमेरिकायां राष्ट्रपतिनिर्वाचने डेमोक्रेटिक दलस्य जो बाइडेनः विजयम् अवाप्तवान्। आगामि जनवरी मासे असौ शपथवचनं स्वीकरिष्यति। भो संस्कृत पिपठिषवः विश्वस्य कोऽपि जनः कदापि संस्कृतं पठितुं शक्नोति। केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठे इदानीं समुपस्थितोऽस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य मुख्य स्वाध्याय पीठस्य निदेशकाः प्रोफेसर सुकान्त सेनापतिवर्याः। तेषां साक्षात्काराय समुपस्थितोऽस्ति अस्माकं सहयोगी सुनील जोशी। संस्कृत भाषायाः अनन्य सेवकाः भारतीय दर्शनशास्त्रस्य मनीषिमूर्धन्याः संस्कृत साहित्य सौहित्य समूर्जित मेधा मंडिताः विशिष्टाः विख्याताः विद्वांसः प्रोफेसर सुकान्त कुमार सेनापति वर्याः संस्कृत साप्ताहिक्याः अस्मिन् दीपावली विशेषाङ्के अस्माभिः सार्धं विशिष्ट संवादाय अस्ति संयुक्ताः। मान्य महोदयाः अस्मिन् दीपमालिकोत्सव पर्वावसरे माङ्गलिक भावभरितैः संस्कृत शब्द दीपैः तत्र भवते स्वागतं व्याहरत्ययं स्वस्तिवाचकः सुनील जोशी। मान्य महानुभाव भवान् लेखकत्वेन विशिष्य च कथाकारकत्वेनापि संस्कृत जगति महीयते। भवता सुकान्त कथा 20 इत्याख्यः एकः नैतिक कथा संग्रहोऽपि रचितोऽस्ति। एतदर्थं श्री अरविन्द भारतीय संस्कृति संस्थानेन भवते संस्कृत बाल विभूषणम् इति सम्मानोऽस्ति प्रदत्तः। तत्र ग्रन्थे कीदृश्यः कथाः सन्ति गुम्फिताः तद्विषये श्रोतृजनेभ्यः प्रतिपाद्यतां कृपया। सुकान्त कथाविंशति पुस्तकस्य सन्दर्भे सुकान्त कथाविंशति इति कश्चन लघुग्रन्थः मया विरचितः वर्तते। यत्र 20 कथानां संग्रहः वर्तते। एतस्य ग्रन्थस्य रचनायां तात्पर्यं वर्तते परस्परमित्रता, सद्भावः, परोपकारः, सत्यम्, अहिंसा, नैतिकगुणादीनां विकासः, धैर्यादि धारणम् एवं विविध जीवनमूल्यानां विकासार्थम् अत्र विद्यमानाः कथाः उपदिशन्ति, मार्गं दर्शयन्ति। अत्र सांस्कृतिक पारम्परिक कथाः, नीतिनिष्ठाः कथाः मया संगृहीताः सन्ति। एतस्मिन् ग्रन्थे न केवलं भाषाशिक्षणम् अपितु नैतिक मूल्यबोधस्यापि अत्र महत्त्वं वर्तते। संस्कृत साहित्यस्य, संस्कृत भाषायाः सौन्दर्यं, शैली इत्यादीनां विषये भवन्तः अस्मात् ज्ञातुं प्रभवन्ति। प्रोफेसर सेनापति वर्य संस्कृत कथा साहित्यम् अतिरिच्य भवान् संस्कृतस्य उपन्यास विधायाम् अपि नैजीं रचनाधर्मितां प्रकटयति तराम्। अहं प्रष्टुम् ईहे यत् संस्कृतस्य उपन्यास विधया कथं संस्कृतानुरागिणश्च जनाः शीघ्रमेव समृद्ध संस्कृत साहित्योन्मुखिनः लेखकाः, सर्जकाः, वक्तारो वा भवितुं प्रभवन्ति। मया उपन्यास विषये यत् कार्यं कृतम्, उपन्यास विधा विषये तस्य महोदयस्य प्रश्नः अस्ति। तत्र अहम् एतद् वक्तुं शक्नोमि, गद्यकाव्य सौन्दर्यं संस्कृत भाषायां कथं वर्तते, अपि च आधुनिक संस्कृत साहित्यस्य समृद्धि लेखनादिद्वारा कथं भवितुम् अर्हति, एतादृशानां विषयाणां तत्र मया उल्लेखः कृतः। विशिष्य मया यः लघु उपन्यासः रचितः तस्य नाम वर्तते अरक्षितः तिष्ठति दैव रक्षितः इति। यस्य रक्षणं समाजे कोऽपि न कर्तुं शक्नोति, तस्य रक्षणं यः दीनः दरिद्रः तस्य रक्षणं स्वयं भगवान् कर्तुं प्रभवति इति। तत् तद् उपन्यासव्याजेन यस्य विधि यस्य अनुकूलः वर्तते तस्य किमपि कश्चित् कर्तुं न शक्नोति इति उपन्यासे मया तत्र उपनिबद्धं वर्तते। एवं एतादृशस्य लेखनस्य तात्पर्यमस्ति अन्येपि अस्माकं छात्राः संस्कृत अनुरागिणः संस्कृत साहित्यं प्रति एवं किञ्चित् विलिख्य आधुनिक संस्कृत साहित्यस्य समृद्धिं साधयेयुः इति मार्गदर्शनमपि भवितुम् अर्हति इति एतावत् मम तात्पर्यम्। मान्यवर, भवान् केन्द्रीय संस्कृत विश्वविद्यालयस्य दूरस्थ शिक्षा संस्थानस्य मुक्त स्वाध्याय पीठम् इत्यस्य निदेशको वर्तते। वयं ज्ञातुम् इच्छामो यत् पीठेनानेन किं निभाः जनहृदयावर्जकाः संस्कृत शिक्षण कार्यक्रमाः समस्तेऽपि देशे विद्यार्थिनां कृते
सन्ति समनुष्ठीयमानाः। अहं केन्द्रीय संस्कृत विश्वविद्यालये देहलीस्थ जनकपुरीस्थ केन्द्रीय संस्कृत विश्वविद्यालये मुक्तस्वाध्यायपीठे जनाकर्षकं डिस्टेंस मोड मध्ये किं कार्यं करोमि इति तत्र मम इदं वक्तव्यमस्ति। ये जनाः अस्माकं भारतीय संस्कृतिं ज्ञातुम् इच्छन्ति, संस्कृतं वा पठितुम् इच्छन्ति, यदा ते छात्रावस्थायाम् आसन् तदानीं पठितुम् अवसरं न प्राप्तवन्तः अथवा येन केनापि कारणेन संस्कृत अध्ययनात् वञ्चिताः आसन्, तादृशाणां कृते सु अवसरं प्रददाति अस्माकं विश्वविद्यालयः दूरस्थशिक्षा माध्यमेन। अस्मिन् दूरस्थशिक्षा कार्यक्रमे अस्माभिः सामाजिकानुद्दिश्य डिप्लोमा पाठ्यक्रमः प्रारब्धः वर्तते, यत्र विषयाः अस्माकं बौद्धिकविकासार्थं सामाजिकविकासार्थं निर्दिष्टाः वर्तन्ते। तद् यथा नूतनतया अस्मिन् सत्रे वयं सामाजिकानां कृते प्रारब्धं कर्तुं गच्छामः। आयुर्वेदसाहित्यं, योगसाहित्यं, ज्योतिषशास्त्रं, वास्तुशास्त्रं, रामायणं, भगवद्गीता एतादृशानां विषयाणां तत्र कार्यान्वयनं कर्तुं वयं कृतनिश्चयाः। मान्य महोदयाः, वाग्घरिणा तत्र भवता सारगर्भित जीवन दर्शनं सरलया गिरा अस्माकं श्रोतृजनेभ्यः सम्प्रस्तुतम्। एतदर्थं भवते वाग्घरये पौनः पुन्येन धन्यवादान् वितनोमि। प्रियाः संस्कृतानुरागिणः श्रोतारः, सम्प्रति संस्कृत दिग्दर्शनम् इति प्रभागे संस्कृत जगतः विधीयमानाः नाना गतिविधयः उपस्थाप्यन्ते। अस्माकं सहयोगिना गोविन्द वल्लभेन। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये नवम्बर मासस्य 9 दिनांके अपादानकारकम् इत्यस्मिन् विषये राष्ट्रिय अन्तर्जालीय संगोष्ठी समायोजिता अभवत्। अस्यां संगोष्ठ्यां देशस्य प्रमुखाः वैयाकरणाः उपस्थिताः आसन्। मासस्यास्य 10 दिनांके कैथलस्थितस्य महर्षि वाल्मीकि संस्कृत विश्वविद्यालये भगिनी निवेदितायाः जीवनदर्शनम् इति विषये व्याख्यानमालायाः आयोजनम् अभवत्। सम्पूर्णानन्द संस्कृत विश्वविद्यालये 12 दिनांके उच्चशिक्षायाः गुणवत्ता इति विषये प्राध्यापकान् उद्दिश्य अन्तर्जालीय संगोष्ठी समायोजिता अभवत्। संगोष्ठ्याम् अस्यां नवीन राष्ट्रिय शिक्षानीतौ उच्चशिक्षा सम्बन्धितानां विषयाणां चर्चा अभवत्। तिरुपति स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य अन्तर्जालीय प्रमाणपत्रीय पाठ्यसत्रस्य पञ्जीकरणस्य अन्तिमतिथिः नवम्बर मासस्य 14 दिनांकं वर्तते। अथ च दूरस्थशिक्षायाः प्रवेशाय अन्तिमतिथिः 15 दिनांकम् अस्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य पाठ्यक्रमे परिवर्तनाय विद्यापरिषदोपवेशनं सम्पन्नम्। अस्मिन् उपवेशने नूतन राष्ट्रिय शिक्षा नीतेरनुगुणं पाठ्यक्रम संरचना मासत्रये कर्तव्या इत्यपि निर्णीतम्। प्रसारभारत्या दूरदर्शनवाहिन्याः संस्कृत एकांशे अनुबन्धाधारेण नियुक्तये विज्ञापनमेकं प्रसारितम् अस्ति, यस्मिन् वार्ताः सम्पादकद्वयस्य अथ च प्रवाचकवार्ताहरद्वयस्य रिक्तयो वर्णिताः। आवेदनाय नवम्बर मासस्य 21 दिनांकः अन्तिमो दिवसः विद्यते। अयि प्रियाः रसिकाः श्रोतारः, यथा वयं सर्वे जानीमः यत् अद्य बालदिवसः अस्ति। अस्मिन्नेव अवसरे बालानां गीतं कस्य मनः न मुमुद्यते। बालमनोवल्लरी इति प्रभागः संस्कृत बालगीतमाध्यमेन बालेषु संस्कृताय रुचिसंवर्धनं करोति। इदानीं बालमनोवल्लरी इति प्रभागे महाराष्ट्रस्य सांगलीतः वेदिका राइम इत्यस्य सौजन्येन प्राप्तं मधुरं बालगीतं आस्वादयामः। डम डम डमरुः डम डिण्डिमः डम डम सर्वत्र। डम डम डक्का डम डम डौलः डम डम सर्वत्र। डम डम डमरुः डम डिण्डिमः डम डम सर्वत्र।
घण्टा वीणा तुं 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 तम्बुरवाद्यं करोति शब्दम् वदति कांसतालः संवादिनी वेणुः पुरतः झन् झन् वदति कांसतालः संवादिनी वेणुः पुरतः प्रियाः रसिकाः श्रोतारः एकं भारतं श्रेष्ठ भारतम् इत्यस्मिन् भागे संस्कृतभाषा सर्वाः भाषाः एकस्मिन् सूत्रे उपनिबध्नाति। अद्य दीपावली पर्वणः विषये संस्कृत हिन्दी कन्नड भाषासु जानीमः अस्माकं सहयोगिन्या मुदिता वेतालेन। प्रथमं वाक्यमस्ति अद्य को विशेषः। पहला वाक्य है आज क्या विशेष है। कन्नड़ में इंदु एनु विशेष। द्वितीयं वाक्यमस्ति अद्य दीपावली अस्ति। दूसरा वाक्य है आज दीपावली है। कन्नड़ में इंदु दीपावली इदे। तृतीयं वाक्यमस्ति दीपावल्यां जनाः किं कुर्वन्ति। तीसरा वाक्य है दीपावली पर लोग क्या करते हैं। कन्नड़ में दीपावलीय दिवस जनरू एन मार्तारे। चतुर्थं वाक्यमस्ति दीपावल्यां जनाः महालक्ष्म्याः पूजनं कुर्वन्ति। चौथा वाक्य है दीपावली पर लोग महालक्ष्मी की पूजा करते हैं। कन्नड़ में दीपावलीय दिन जनरू महालक्ष्मी पूजे मार्तारे। पंचमं वाक्यमस्ति अस्मिन् दिने जनाः परस्परं सुखपूर्वकं मिलन्ति। पांचवा वाक्य है इस दिन लोग एक दूसरे से सुखपूर्वक मिलते हैं। कन्नड़ में आ दिन जनरू परस्पर भेटी अगतरे। प्रियाः आन्वीक्षकी शुश्रूषवः सम्प्रति क्रमः सप्ताहावधौ ऐतिहासिकानां घटनानाम् उल्लेखस्य। नवम्बर मासस्य 9 दिनाङ्के भाई मतिदासस्य भाई सतीदासस्य च बलिदान दिवसः आसीत्। नवम्बर मासस्य 11 दिनाङ्के गुरु तेग बहादुर वर्यस्य बलिदान दिवसः अवर्तत। 13 नवम्बर दिनाङ्के पंजाब सिंह इत्यभिधानेन विख्यातः महाराजा रणजीत सिंहस्य जन्मदिवसः आसीत्। 14 नवम्बर दिनाङ्के प्रसिद्धस्य वैज्ञानिकस्य वीर बल साहनी वर्यस्य जन्मदिवसः आसीत्। नवम्बर मासस्य 14 दिनाङ्के स्वतन्त्र भारतस्य प्रथम प्रधानमन्त्रिणः पण्डित जवाहरलाल नेहरू वर्यस्य जन्मदिवसः परिपाल्यते। प्रियाः श्रोतारः सम्प्रति अवसान वेला समायाति। भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकं ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com। अग्रिमे सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थास्यामः। अन्ते पुनरेकवारं दीपावल्याः अनेकाभिः शुभकामनाभिः सह सर्वेभ्यः सादरम् अभिवादनम्। शुभं मङ्गलम्।